ओम श्री परमात्मने नमः। ओम नमो भगवते वासुदेवाय। अथ श्रीमद्भगवद्गीता तृतीयोऽध्यायः कर्मयोग। अर्जुनोवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणिं घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि वमे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानं कर्मयोगेन योगिनाम्। न कर्मणामनारम्भः नैष्कर्म्यं पुरुषो स्मृते न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृन् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजे गुणे। कर्मेन्द्रियाणि संयम्य इह आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्तु इन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रिये कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरजत्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मण्यन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कुन्तेय मुक्तसङ्गः समाचरम्। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापते अनेन प्रसविस्वद्धं मेषवोस्तिष्ठ कामधु। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयपरम् अवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभावितः तैर्दत्तान् प्रदायभ्यो यो भुङ्क्तेस्तेन एव सम्। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जन्ते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नाद्भवति भूतानि पर्जन्यादन्नसम्भवम् यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः। कर्म ब्रह्मो भवद्विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति ह्यः अघायुरिन्द्रियरामो मुघं पार्थस्य जीवति। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तस्य मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृते तेनः कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादशक्तः सततं कार्यं कर्म समाचर अशोक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मण्येव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यज्जदाचरति श्रेष्ठस्तत्तु देवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। यदि हेहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम बत्मानुवर्तन्ते मनुष्यः पार्थ सर्वशः। उच्छिदैर्मे लोकान् न कुर्यं कर्म चेदहं शङ्करस्य च कर्तास्याम् उपहन्यामि प्रजाः। सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तः चिकीर्षु लोकसङ्ग्रहम्। न बुद्धिभेदं जनेद् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः
अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववेत्तो मावाहो गुणकर्मविभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेन् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मयोगं चेतसा निराशिर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढस्तान् विद्धि नष्टान् चेतसा सदृशं चेष्टते स्वस्वः प्रकृतिर्ज्ञानवानपि प्रकृतिं जानति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियाशार्थे रागद्वेषव्यवस्थितौ तैर्नवशमागच्छत्यो ह्यस्य परिपन्थिनो श्रेयान् स्वधर्मविगुणः परधर्मात् सुनिष्ठितान् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुनोवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वासनेय बलादेव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भव महासन महापाप्मा विद्येनमिह वैरिणं धूमेन व्रियते वर्णिर्यथादर्शो मलेन च यथोल्बेन वृतो गर्भस्तथा तेन दमवृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्स्फुरणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोह्यत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वम् इन्द्रियाण्याद्यो नियम्य भरतर्षभ पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्यायुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्थभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरिः ओं तत्सत्।